दशकं 54 कालीयविषबाधितानां गोपानाम् उज्जीवनम्। त्वत्सेवोत्कटसौभरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले ताक्ष्यं साक्षात् ऐक्षताग्रे कदाचित् त्वद्वाहं तं संक्षुधं तृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता। तस्मिन् काले कालीयः क्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्बोजभाजा पक्षक्षिप्तः तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षता क्ष्वेलवेगात् पक्षिव्रातापेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातं काले तस्मिन् एकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्दाम ग्रीष्मभीष्मोष्मतप्ताः गोपाला व्यापिबन् क्ष्वेलतोऽयं नश्याज्जीवन् विच्युताङ्क्ष्मातले तान् विश्वान् पश्यन् अच्युतं त्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्भोर्वर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गोष्विश्रुतिता गोपसङ्गाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाः क्षणेन स्वीतानन्दा त्वां च दृष्ट्वा पुरस्तात् द्रागाववृ सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्द्यम् उद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्त्यः काचिदानन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपै नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गै अस्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात् पायावायुगेहादिवास। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।